तस्मै श्रीगुरवे नमः तस्मै श्री गुरवे नमः श्रीरामकृष्णः भक्त्या एव सर्वं लभ्यते यस्मै ब्रह्मज्ञानम् आवश्यकं सः भक्तिमतावलम्बी अस्ति चेत् ब्रह्मज्ञानम् अपि तेन लभ्यते भगवत्कृपा एका अस्ति चेत् ज्ञानस्य अभावः कदापि न भवति कामारपुकुरे जनाः व्रीहिमापनं कुर्वन्ति तदा एकः राशिः यदा समाप्यते तदा अपरः अन्यं राशिं नुदति तथा एव भगवती ज्ञानराशिं नुत्वा यच्छन्ती एव भवति भक्त्या एव सर्वं प्राप्तुं शक्यते भगवती प्रीतिः भवति चेत् कस्यापि अभावः न भवति कस्मिंश्चित् दिने भगवत्याः समीपे कार्तिकेयगणेशौ उपविष्टौ आस्ताम् सा कण्ठे एकं रत्नखचितहारं धृतवती आसीत् भगवती तौ अवदत् युवयोः द्वयोः यः प्रथमम् अमुं ब्रह्माण्डं प्रदक्षिणीकृत्य आगच्छति तस्मै एतं हारं ददामि इति कार्तिकेयः अनुक्षणं मयूरम् आरुह्य प्रस्थितवानेव। गणेशः सावकाशं भगवतीं प्रदक्षिणीकृत्य तस्यै साष्टाङ्गप्रणामं कृतवान् मातुः गर्भे एव समस्तं ब्रह्माण्डम् अस्ति इति तेन ज्ञातमासीत् भगवती प्रसन्ना भूत्वा गणेशस्य कण्ठे हारं स्थापितवती कार्तिकेयस्य आगमने बहुकालः अभवत् सः यदा प्रत्यागतवान् तदा गणेशः हा कण्ठे हारं धृत्वा उपविष्टवान् आसीत् यत् तत् दृष्टवान् अहं हृदं भगवतीं मातः वेदवेदान्तेषु यदस्ति तत् माम् आवेदय पुराणतन्त्रेषु यदस्ति तदपि माम् आवेदय इति प्रार्थितवान् सा एकैकशः माम् आवेदितवती सा मां सर्वं दर्शितवती अस्ति सर्वत्र शिवशक्तीस्तः इति कस्मिंश्चित् दिने दर्शितवती सर्वत्र शिवशक्त्योः क्रीडा एव प्रचलन्ती अस्ति यत् तत् मया दृष्टं मनुष्येषु प्राणिषु तरुषु लतासु सर्वेषु शिवशक्तिस्तः यत् तत् अहं दृष्टवान् एकैकस्मिन्नपि पुरुषप्रकृत्योः क्रीडाम् अहं दृष्टवान् अपरस्मिन् दिने पर्वतसदृशः उन्नतनरशरीरराशिः दृष्टः तत्र अन्यत् किमपि नासीत् अहं तस्मिन् राशौ एकः एव उपविष्टवान् आसम् अन्यदा कदाचित् मां महासमुद्रं दर्शितवती अहं लवणपुत्थलिका भूत्वा तत्समुद्रमापनं कर्तुं गच्छामि स्म तथा एव गत्वा गुरोः कृपया शिलारूपेण परिवृत्तः अभवम् तदा एका महानौका दृष्टा सहसा अहं ताम् आरूढवान् गुरुः एव कर्णधारः सच्चिदानन्दगुरवे त्वं प्रतिदिनं प्रार्थनां समर्पयन्नसि वा मास्टरः आं समर्पयन्नस्मि श्रीरामकृष्णः अनन्तरमहं पुनः समुद्रे कूर्दित्वा मीनः अभवम् पश्चात् सच्चिदानन्दसागरे आनन्देन अहमेव तरामि स्म एतत् सर्वं भगवती मां दर्शितवती एते सर्वे अतीवगुह्यविषयाः केवलं विचारेण किं वा ज्ञातुं शक्येत यदा भगवान् एव दर्शयति तदा सर्वं ज्ञायते तदा ज्ञानस्य अभावः एव न भवति